श्रीश्यामला पञ्चाशत्स्वर वर्णमालिका स्तोत्रम्। वन्देऽहं वनजेक्षणां वसुमतीं वाग्देवितां वैष्णवीं शब्दब्रह्ममयीं शशाङ्कवदनां शातोदरीं शाङ्करीं षड्बीजां सशिवां समञ्चितपदामाधारचक्रे स्थितां चिद्रूपां सकलेप्सितार्थवरदां बालां भजे श्यामलां बालां भास्करभासमप्रभयुतां भीमेश्वरीं भारतीं माणिक्याञ्चित हारिणीमभयदां योनिस्थितेयं पदां ह्रां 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 हीं कमयीं रजस्तमहरीं लम्बीजमोङ्कारिणीं चिद्रूपां सकलेप्सितार्थवरदां बालां भजे श्यामलां डं ढं नं तमक्षरीं तव कालान्ताद्याकृति तुर्यगां धं धं नं नवकोटिमूर्तिसहिता नादं सबिन्दुकलां पं फं मन्त्रफलप्रदां प्रतिपदां नाभौ सचक्रे स्थितां चिद्रूपां सकलेप्सितार्थवरदां बालां भजे श्यामलां खं खं गं गमयीं गजास्य जननीं गणप्रियामागमीं छं छं जं झं जन क्वणि घनु घिनु जङ्कारपादां रमां ञं ठं ठं हृदये स्थितां किनिकिनी नादौ करो कङ्कणां चिद्रूपां सकलेप्सितार्थवरदां बालां भजे श्यामलाम् अम् आं इं इमयीं इहैव सुखदामीकार उपमां रुं रुं लुं सहवर्णपीठनिलये लूङ्कार ऐं ऐं सदा ॐ औं अन्नमये अह स्तवनु तामानन्दमानन्दिनीं चिद्रूपं सकलेप्सितार्थवरदां बालां भजे श्यामलां हं क्षं ब्रह्ममयीं द्विपत्रकमलां भ्रूमध्यपीठे स्थिताम् इडापिङ्गलमध्यदेशगमनामिष्टार्थसन्दायिनीम् आरोह प्रतिरोह यन्त्रभरितां साक्षात् सुषुम्नां कलां चिद्रूपां सकलेप्सितार्थवरदां बालां भजे श्यामलां ब्रह्मेशादिसमस्तमौनि ऋषिभिर्देवैः सदा ध्यायिनीं ब्रह्मास्थाननिवेशिनीं तव कलां तारं सहस्रांशके कव्यं कव्यमयीं खगेशविनुतां कं रूपिमोङ्कारिणीं चिद्रूपं सकलेप्सितार्थवरदां बालां भजे श्यामलां चक्रान्ये सतु सप्तमन्तर्गते वर्णात्मिके तां श्रियं नादं बिन्दुकलामयीं चरहिते निःशब्दनिर्व्यापके निर्व्यक्तं च निरञ्जनी निरवयां श्रीयन्त्रमात्रां परां चिद्रूपां सकलेप्सितार्थवरदां बालां भजे श्यामलां बालामालमनोहरां प्रतिदिनं वाञ्छन्ति वाच्यं पठेत् वेदे शास्त्रविवादकालसमये स्थित्वा सभा मध्यमे 50 स्वरवर्णमालिकामयां जिह्वाग्रसंस्था पठेत् धर्मात्ता किल कामविच्छितकृपाः सिद्ध्यन्ति मोक्षं तथा इति श्रीश्यामला 50 स्वरवर्णमालिका स्तोत्रम्।